वेन्न सन्तोषदेः मधुनक्तमुदोषमुक्तात्मकं रजः मदद्यवरस्य पिता मदमान्नो वनस्पतिर्मदमान्मस्तशौर्यः मा दीर्घावो पुन्दरः लक्ष्मी गणपतये नमः मधुना श्रवयामि मधुस्नानान् साधुपवस्य दिव्याय जन्मने सादरीन्द्रमदाभ्यः लक्ष्मी गणपतये नमः शर्करया श्रवयामि शर्करा स्नानानन्तरं शुद्धोदकेन स्नापयामि यात्रेर्या अपला अपुशास्तानो मुञ्चन्त्वगुम्नसः लक्ष्मी गणपतये नमः फलोदकेन स्नापयामि फलोदकस्नानानन्तरं शुद्धोदकेन स्नापयामि ॐ आपोष्टौर्जेददातन महेरनाजचक्षसे यो वश्वतमूर्धस्य पादतेनः शतेर्व मातरः तस्मारङ्गमामो शिक्षा जिन्वता पदाने तम गुणत्रयातीतः तम देहत्रयातीतः तम कालत्रयातीतः तम मोराधाराशितोष नित्या तम शक्तित्रयात्मकः त्वां योगिनोऽध्यायिनोदयाद एकदन्तं चतुरहस्तं वाशमं कुशधारिणा रतञ्जवरं नस्य विभ्रारं मोषकध्वज रक्तं लम्बोदरं शोर्पकण्डकं रक्तमासुजा रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुभोजिता भक्त्यार्कम्पिनं देवं जगत्कारणमच्युता आविर्भूतञ्जलष्टाज प्रकृते पुरुषात्परा एवं ध्याय नमो गणपतये नमः प्रमदपतये स्वस्वन्दस्सनोभिः विषयमदेवैदं यदाजः स्वस्न इन्द्रावृद्धस्रवाः स्वस्य नः पूषा विश्ववेदाः स्वस्य नः साक्षो अश्वनेमिः स्वस्य ॐ शां देः अयरो अमृताभिषेकास्तु प्रत्यक्षवस्त्रं समर्पयामि ॐ युवासवासा प्रवेदागात्समुत्सेयान् भवति जायमानः तन्धीरा सङ्कवर्णन्ति स्वादियो मनसा देवयन्तः कार्पासवस्त्रं समर्पयामि यज्ञोपवीतार्थे यज्ञोपवेदं बलमस्तु तेजः अयं मुहूर्तस्मुहूर्त अस्तु ॐ गन्धद्वारान्द्रादर्शां नित्यपुष्टाङ्गरीशने ईश्वरीं शरणि आगर्य जय देव लम्बवक्रातुण्डाद्रीनायना दाष्टामाटा पट्पाये सदना संकष्टे भावे निर्वाणे रक्षामे सर्वरवन्दानां जय देव जय मंगलमूर्ति वो श्री मंगलमूर्ति दर्शनमार्थे मानकामना कुरते जय देव मंगल नीराजन आराधिकं दर्शयामि जलेन प्रदक्षिणं समर्पयामि प्रजापतिं मनसा ध्यायन् ॐ स्वाहा वायुव्यादि आग्नेयग्रहपर्यन्तं प्रजापतये स्वाहा प्रजापतये दन्नपमा सृचाग्ने स्वाहा अग्ने दन्नपमा एकं द्वे त्रीणि चत्वारि दक्षिणपूर्वदेशे सोमाय स्वाहा सोमाय दन्नपमा एकं द्वे त्रीणि चत्वारि मध्याग्ने स्वाहा अग्ने दन्नपमा समं पूर्वे सर्वमेवाप्नोति अतो यं वै पूर्णाहुतिः अस्यमेव प्रतिष्ठति स्वाहा पूर्णाहुति मुहूर्तकाल సమయే ఒకసారి సూర్యునికి నమస్కారం చేసుకోండి సూర్యాదీనాం నవానాం గ్రహాణాం అత్యంత दशमे नवदशतम एकविंशतिशमे त्रयोविंशतिशमे पंचविंशतिशमे सप्तविंशतिशमे नवविंशतिशमे एकत्रिंशतिशमे